अथ श्रीधनलक्ष्मीस्तोत्रम्। धनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। देव्यो उवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसैव धनप्रदं। शिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया। स सीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य प्रणमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं शुद्धनानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्रह्मण्यैरास्तिकोत्तमै धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवांशभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयतां यथा कामं कामधेनुस्वरूपिणीं। धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणाम्भोजे सिद्धिसर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमालानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकैकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधरे धरालये प्रयच्छ यजमानाय धनं धर्मेकसाधनं। मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे। वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव। ब्रह्मण्यै ब्राह्मण्यै पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधि शमनं सुधनप्रदं
श्रीकरे शङ्करे श्रीदे प्रसीदे मयि किङ्करे पार्वतीशप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु तत्प्रसादान्मे धनधान्यादिसम्पदः इति श्रीधनलक्ष्मीस्तोत्रं सम्पूर्णम्।